जय सिया राम आप सभी को। आइए हम लोग रुद्राष्टाध्यायी के दूसरे अध्याय में 5 मंत्रों का अध्ययन हम लोगों ने किया। आज 5 मंत्र के बाद के मंत्रों का अध्ययन करना प्रारंभ करते हैं। हरि ओम तस्मादज्ञात् सर्वभूताः तस्मादज्ञात् सर्वभूताः संभृतं प्रेखदाज्यं संभृतं प्रेखदाज्यं पशुस्तांश्चक्रे वायव्या पशुस्तांश्चक्रे वायव्या नारण्याग्राम्याश्च ये नारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वभूताः संभृतं प्रेखदाज्यं पशुस्तांश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वभूताः संभृतं प्रेखदाज्यं पशुस्तांश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वभूतारीचाः तस्मादज्ञात् सर्वभूतारीचाः सामानि जदनीरे सामानि जदनीरे छन्दागुंसि जदनीरे तस्माद्याजुस्तस्मादजायत छन्दागुंसि जदनीरे तस्माद्याजुस्तस्मादजायत तस्मादज्ञात् सर्वभूतारीचाः सामानि जदनीरे छन्दागुंसि जदनीरे तस्मादज्ञो तस्मादजायत तस्मादज्ञात् सर्वभूतारीचाः सामानि जदनीरे छन्दागुंसि जदनीरे तस्माद्यजुस्तस्मादजायत तस्मादसवा अजायन्त जेके शोभयादतः तस्मादसवा अजायन्त जेके चोभयादतः गावो हजदनीरे तस्माज्जाता अजावयः गावो हजदनीरे तस्माज्जाता अजावयः तस्मादसवा अजायन्त जेके चोभयादतः गावो हजदनीरे तस्माज्जाता अजावयः तं जज्ञं बर्हिः प्रोक्षन् पुरुखं जगतामग्रतः तं जज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च ये। तं यज्ञं बर्हिषि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तं यज्ञं बर्हिषि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये यत्पुरुषं व्याददुः कतिधा व्यकल्पयन् यत्पुरुषं व्याददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते यत्पुरुषं व्याददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते यत्पुरुषं व्याददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरु पादा उच्येते। हरिः ओम हरिः ओम। दूसरे अध्याय के 10 मंत्र हम लोगों का आज हो चुका है। आगे की क्लास में आगे फिर से 5 मंत्रों का अध्ययन करेंगे। आप सभी इस वीडियो को देख करके पुरुष सूक्त का अध्ययन करना श्रवण कर सकते हैं। अगर आपको इस वीडियो में कहीं भी त्रुटि लगे या कोई भी संदेह लगे तो कमेंट के माध्यम से बताएं, जिसे और ठीक किया जा सकता है। जय श्री राम, जय श्री मन्नारायण।